भगवान् श्री परशुराम प्रातः स्मरणम्। ॐ नमो भगवते श्री परशुरामाय नमः। प्रातः स्मरामि भृगुनाथमुखारविन्दम्। प्रातर्नमामि भृगुनाथपदारविन्दम्। प्रातर्जपामि वचसा भृगुनाथनामम्। प्रातर्भजामि भृगुनाथमनाथबन्धुम्। श्रीराम भार्गवपदं मनसा भजामि। श्रीराम भार्गवपदं वचसा स्मरामि। श्रीराम भार्गवपदं हीन सदा नमामि। श्रीराम भार्गवपदं शरणं प्रपद्ये। श्री भार्गवं ब्रह्मसमानरूपम् जितेन्द्रियं वेदविदां वरिष्ठम्। श्रीरेणुकायाः जठरात्प्रसूतं नमामि मुदा जमदग्निपुत्रम्। नमः परशुरामाय जामदग्नाय ते नमः। ब्रह्मदेवाय देवाय रेणुकाशुनवे नमः। दुःखदारिद्र्यहर्तारं दातारं सर्वसम्पदां परशुरामं महावीरं भूयो भूयो नमाम्यहम्। श्लोकपञ्चविधं स्तोत्रम् प्रातःकाले सूर्यः पठेत् सर्वरूपविनिर्मुक्तो सर्वत्र विजयी भवेत् इति श्रीभद्रिप्रसाद महर्षिकृतं प्रातः स्मरणम्।